नमो नमः। एतस्मिन् श्लोकानाम् अन्वयक्रमप्रपञ्चे कोविदस्य सप्तमपाठं प्रविशामः। कथानकं किञ्चित् स्मरामः चेत् यत्र स्मः तत्र प्राप्तुं शक्नुमः। महाराजा दिलीपः गोरक्षणार्थं तया सह गतवान् अस्ति। तत्र सिंहः, यः देवदारुवृक्षस्य संरक्षकः, भगवतः शङ्करस्य किङ्करः, सः तस्य उपदेशं करोति इति स्थितिं वयं प्राप्तवन्तः स्मः। तस्यां स्थितौ एषः अग्रिमः श्लोकः। श्लोकं पठामः। अथान्धकारं गिरिगह्वराणां दंष्ट्रामयूखैः शकलानि कुर्वन् भूयः स भूतेश्वर पार्श्ववर्ती किञ्चित् विहस्यार्थपतिं बभाषे इति। श्लोकेऽस्मिन् विद्यमानानां पदानां विभागं कुर्मः। अथ अन्धकारं गिरिगह्वराणां दंष्ट्रामयूखैः शकलानि कुर्वन् भूयः सः भूतेश्वर पार्श्ववर्ती किञ्चित् विहस्य अर्थपतिं बभाषे इति। एतेषां पदानाम् अन्वयं पश्यामः। अथ भूतेश्वर पार्श्ववर्ती सः गिरिगह्वराणाम् अन्धकारं दंष्ट्रामयूखैः शकलानि कुर्वन् किञ्चित् विहस्य अर्थपतिं भूयः बभाषे इति। तात्पर्यम् एतस्य श्लोकस्य एवं भवति। दिलीपः यदा मदीयं जीवं दत्त्वा धेनुं रक्षामि इति सूचितवान्, तदा तस्य वचनं श्रुत्वा सिंहः अहसत्। यदा सः हसितवान् तदा तस्य दंष्ट्राणां प्रभा प्रसृता अभवत्। सा प्रभा गिरेः गुहानाम् अन्धकारं सर्वं चूर्णीकुर्वती इव भासते स्म। ततः सिंहः किञ्चित् हसित्वा उक्तवान् इति। एषः मम प्राणं स्वीकरोतु किन्तु धेनुं त्यजतु इति यदा उक्तवान् तदा सिंहः उच्चैः हसितवान्। सिंहः सः इति कारणेन यदा हसितवान् तदा तस्य दन्तानां या प्रभा आसीत्, यः प्रकाशः आसीत्, तेन प्रकाशेन गिरिगह्वराणां तासां गुहानाम् अन्धकारः एव नष्टः जातः, चूर्णीकृतः इति शब्दप्रयोगः अस्ति। तथा तस्य दन्तस्य प्रभावः तत्र आसीत्। एवं उच्चैः हसन् सः सिंहः तं महाराजं, दिलीपमहाराजम् उक्तवान् इति तस्य श्लोकस्य सामान्य तात्पर्यार्थः। तस्मिन् श्लोके अथ अन्धकारम् इति एकः सन्धिः, किञ्चित् विहस्य अर्थपतिम् इति अपरः सन्धिविशेषः, एवं सन्धिद्वयमस्ति। इदानीम् अग्रे अन्वयरचनां पश्यामः। क्रियापदमस्ति बभाषे, उक्तवान् इति अर्थः। कः बभाषे? सः बभाषे। कीदृशः सः? भूतेश्वर पार्श्ववर्ती। पुनः कीदृशः? कुर्वन्। किं कुर्वन्? शकलानि कुर्वन्। कं शकलानि कुर्वन्? अन्धकारं शकलानि कुर्वन्। केषाम् अन्धकारं? गिरिगह्वराणाम् अन्धकारं। कैः कुर्वन्? दंष्ट्रामयूखैः। किं कृत्वा बभाषे? विहस्य बभाषे। कथं विहस्य? किञ्चित् विहस्य। कदा बभाषे? भूयः बभाषे। कम् उद्दिश्य बभाषे? अर्थपतिम् उद्दिश्य बभाषे इति। एतत् प्रकरणपर्यन्तं वयं यान् श्लोकान् पठितवन्तः,
येषां श्लोकानाम् अव्ययरचनां पठितवन्तः तेषु एतावन्तः प्रश्नः प्रायः न आसन्। इत्युक्ते एतावतां प्रश्नप्रकाराणां तत्र योजना न आसीत्। यदि वयमत्र पश्यामः कैः, किं कृत्वा, कथं, कदा इति विविधाः प्रश्नाः सन्ति। यथा वयं कोविदपुस्तकस्य एतस्य प्रकरणस्य आरम्भसमये दृष्टवन्तः, सप्तककाराणामपि प्रयोगः भवति, किम् इति अव्ययस्य सर्वविभक्तीनां प्रयोगः भवति, विशेषणज्ञानार्थं कीदृशशब्दस्य सर्वविभक्तीनां प्रयोगः भवति इत्यादि तस्य तेषु बहूनामपि विषयाणाम् एतस्मिन् श्लोके अन्तर्भावः अस्ति इति अस्माभिः स्मर्तव्यम्। अग्रे गच्छामः, पदविवरणं पश्यामः। अथ इति अव्ययम् अन्धकारशब्दः अस्ति। अकारान्तः पुंलिङ्गशब्दः द्वितीयाविभक्तेः एकवचनम् अन्धकारम् इति। गिरिगह्वरशब्दः अकारान्तः नपुंसकलिङ्गः, तस्य षष्ठीविभक्तेः बहुवचनं गिरिगह्वराणाम् इति। दंष्ट्रामयूख इति शब्दः अकारान्तः पुंलिङ्गः शब्दः, तस्य शब्दस्य तृतीयाविभक्तेः बहुवचनम् अत्र प्रयुक्तं दंष्ट्रामयूखैः इति। शकलशब्दः नपुंसकलिङ्गशब्दः अकारान्तः द्वितीयाविभक्तेः बहुवचनं। तकारान्तः कुर्वत् इति शब्दः पुंलिङ्गे प्रथमाविभक्तेः एकवचनं दर्शयति। कथं तर्हि कुर्वन् इति रूपं दृश्यते खलु, कुर्वत् इति कथम् उच्यते? एवं सति भवत् इति शब्दः अस्माभिः स्मर्तुं शक्यः। भवान् इति रूपं भवति खलु, तत्र नकारः दृश्यते प्रथमाविभक्तेः एकवचने। अत्रापि कुर्वन् इति भवति। शत्रन्तानि रूपाणि अस्माभिः पठितानि, एतद् तादृशमेव रूपम्। भूयः एतद् अव्ययम्। तद् शब्दः अग्रे दकारान्तः पुंलिङ्गः प्रथमाविभक्तेः एकवचनं दर्शयति, सः इति। भूतेश्वरपार्श्ववर्तिन् इति शब्दः नकारान्तः पुंलिङ्गः प्रथमाविभक्तेः एकवचने अत्र अस्ति। किञ्चित् इति किं? तद् अव्ययम्। विहस्य इत्यपि अव्ययं, किन्तु कीदृशं? वि उपसर्गपूर्वकस्य हस् धातोः ल्यबन्तम् अव्ययं तत्। विहस्य पूर्वतनश्लोके विहाय इति वयं पठितवन्तः, तादृशमेव। अर्थपतिशब्दः इकारान्तः पुंलिङ्गः, तस्य द्वितीयाविभक्तेः एकवचनम् अर्थपतिम् इति। अनन्तरं क्रियापदं भाष धातुः तत्र अस्ति, आत्मनेपदी धातुः एषः, तस्य भूतकालस्य लिट् लकारस्य प्रथमपुरुषस्य एकवचनं तत्र प्रयुक्तम् अस्ति। वयं पश्यन्तः स्मः, सामान्यतया लिट् लकारस्य प्रयोगः एतेषु श्लोकेषु अधिकतया कृतः अस्ति। केवलम् अत्र न, बहुषु काव्येषु वयं रामायणमपि पठामः। इदानीं कोविदस्य अनन्तरं पठितुं शक्नुमः, अतः रामायणमपि स्वीकृत्य पठामः चेत् तत्र तस्य लकारस्य प्रयोगः अधिकतरः अस्ति। तादृशी एव परम्परा तदा आसीत्। इदानीं तु वयं भूतकालः इत्युक्ते लङ् लकारस्य प्रयोगं कदाचित् कुर्मः, कदाचित् क्तवतु प्रत्ययस्य प्रयोगं कुर्मः, किन्तु एतत् सर्वम् अत्यन्तं प्रारम्भिकस्तरे। यदा अस्माभिः काव्यानाम् इतोपि बृहद्ग्रन्थानाम् अध्ययनं करणीयं, तदा एतादृशानामपि रूपाणाम् अध्ययनं करणीयं भवति। सोऽपि एकः हेतुः तादृशस्य रूपस्य अस्माकं पुस्तके स्थापनाय। अग्रे गच्छामः, समासः सन्ति वा इति पश्यामः। गिरेः गह्वराणि, गिरिगह्वराणि इति तेषां षष्ठीतत्पुरुषसमासः गिरिगह्वराणां। दंष्ट्राणां मयूखाः, ते दंष्ट्रमयूखाः षष्ठीतत्पुरुषसमासः। तैः दंष्ट्रमयूखैः इति सोऽपि कश्चन समासः अस्ति। एवं प्रकारेण एषः श्लोकः अस्माभिः अवगतः। तर्हि सः सिंहः
किम् उक्तवान् इति इदानीम् अग्रिमश्लोके पठामः। श्लोकः अस्ति एकातपत्रं जगतः प्रभुत्वं नवं वयः कान्तमिदं वपुश्च अल्पस्य हेतोर्बहुहातुमिच्छन् विचारमूढः प्रतिभासि मे त्वम् इति। कः अर्थः अग्रे स्पष्टः भवति, तावत् पदविभागं पठामः। एकातपत्रं जगतः प्रभुत्वं नवं वयः कान्तम् इदं वपुः च अल्पस्य हेतोः बहु हातुम् इच्छन् विचारमूढः प्रतिभासि मे त्वम्। एतेषां पदानाम् आधारेण वाक्यनिर्माणं कुर्मः चेत् एकातपत्रं जगतः प्रभुत्वं नवं वयः इदं कान्तं वपुः च अल्पस्य हेतोः बहु हातुम् इच्छन् त्वं मे विचारमूढः प्रतिभासि इति सिंहः वदति। किं वदति सः सिंहः? सिंहः वदति, हे राजन्, त्वं विचारं कर्तुम् असमर्थः, विचारमूढः एव असि। यतोहि त्वं लघुभूतायाः धेनोः कारणात् आत्मनः शरीरं, राज्यं, सम्पत्, प्रभुत्वम् इत्यादिकं सर्वं त्यक्तुम् इच्छसि किल? अतः त्वं मूढः इति मे मतिः। तस्य कः तर्कः इत्युक्ते, सः वदति एषा तु एका धेनुः अस्ति, तस्याः एकस्याः धेनोः कृते भवान् यदि स्वस्य शरीरं मह्यम् अर्पयसि तर्हि किं भवेत्? राज्यं, सम्पूर्णसाम्राज्यं, सम्पत्, एतादृश उत्तमशरीरं सर्वमपि त्यक्तं भवति। अतः त्वं मूर्खः एव इति मम भाति इति सः सिंहः वदति। सः तस्य महाराजस्य, दिलीपमहाराजस्य परीक्षां कुर्वन् अस्ति। धेनोः सेवायां तस्य श्रद्धा अस्ति वा, अथवा कुत्रचित् स्वविषये अपि सः चिन्तयति इत्यादि परीक्षार्थं सः एवं पृच्छन् अस्ति। अग्रे पठामः। अन्वयरचना। अत्र पश्यतु, कश्चन विशेष अंशः अस्ति। प्रथमेपि यथा वयं दृष्टवन्तः, सर्वं दृश्यते किन्तु क्रियापदं कुत्र इति कदाचित् भ्रमः भवति। अतः अस्ति इति अत्र अध्याहृतं क्रियापदं, तस्य अध्याहारः कृतः, अस्ति इति चिन्तितं। तर्हि ततः आरम्भः भवति। अस्ति इति मत्वा क्रियापदस्य, नाम अस्ति इति क्रियापदस्य कृते वयं प्रश्नान् पृच्छामः। किम् अस्ति? प्रभुत्वम् अस्ति। कीदृशं प्रभुत्वम्? एकातपत्रं प्रभुत्वं। कस्य प्रभुत्वं? जगतः प्रभुत्वं, सम्पूर्णविश्वस्य प्रभुत्वं। पुनः किमस्ति? वयः अस्ति। कीदृशं वयः? नवं वयः। पुनः किमस्ति? वपुः अस्ति। कीदृशं वपुः? इदं वपुः। पुनः कीदृशं? कान्तं वपुः, कान्तियुक्तं वपुः। इति एकस्य क्रियापदस्य प्रपञ्चः। अपरं क्रियापदमस्ति वा? प्रतिभासि इति। कः प्रतिभासि इति चेत् त्वम् इति बहु सरलतया भवति। शब्दप्रयोगः कृतः, किन्तु न कृतः चेदपि मध्यमपुरुषः इति अस्माभिः अवगन्तुं शक्यते। सि इति मध्यमपुरुषस्य प्रत्ययः इति कारणेन। कीदृशः प्रतिभासि? विचारमूढः प्रतिभासि। कस्मै तथा प्रतिभासि? मे इत्युक्ते मह्यम् इति अर्थः। कथं भूतः त्वम्? इच्छन् त्वं। किं कर्तुम् इच्छन्? हातुम् इच्छन्, त्यक्तुम् इच्छन्। किं हातुं? बहु हातुं। कस्य हेतोः? अल्पस्य हेतोः।
इति कृत्वा क्रियापदद्वयम् एकं दृश्यम् एकम् अदृश्यम् अस्माभिः अध्याहृतं यदस्ति तद् द्वयोः अपि कृते अपेक्षितान् प्रश्नान् कृत्वा अव्ययरचनायाम् अथवा पदविभागे विद्यमानान् सर्वान् अपि शब्दान् सर्वाणि अपि पदानि वयं प्राप्तवन्तः। इदानीं विशेषं पश्यामः। पदविवरणम्। एकातपत्र इति शब्दः अकारान्तः नपुंसकलिङ्गशब्दः, तस्य प्रथमाविभक्तेः एकवचनं। जगत् अस्माकं परिचितशब्दः तकारान्तः नपुंसकलिङ्गः षष्ठीविभक्तेः एकवचनम् अत्र दर्शयति। प्रभुत्वशब्दः कीदृशः? अकारान्तः नपुंसकलिङ्गः प्रथमाविभक्तेः एकवचनं। नवशब्दः एषः कीदृशः? अकारान्तः एव नपुंसकलिङ्गः एव प्रथमाविभक्तेः एकवचनं तस्य शब्दस्य। वयस् इति शब्दः, एतस्य विषयेपि वयं स्मरामः खलु। वयः इति दर्शने अकारान्तः पुंलिङ्गः इति दृश्यते, किन्तु सकारान्तः नपुंसकलिङ्गशब्दः प्रथमाविभक्तेः एकवचनं। कान्तशब्दः कीदृशः? अकारान्तः नपुंसकलिङ्गशब्दः प्रथमाविभक्तेः एकवचनम्। इदम् इति शब्दः अस्ति, कीदृशः सः? मकारान्तः नपुंसकलिङ्गः प्रथमाविभक्तेः एकवचनम्। अपरः यथा वयः इति शब्दः अस्ति तादृशः एव अन्यः सामान्यस्य आरम्भकर्तुः भ्रमं जनयति तादृशः शब्दः। वपुस् शब्दः सकारान्तः नपुंसकलिङ्गशब्दः वपुः इति रूपं भवति प्रथमाविभक्तेः एकवचनं। च इति किम्? अव्ययं तत्। अल्पशब्दः अकारान्तः पुंलिङ्गशब्दः षष्ठीविभक्तेः एकवचनं। हेतुशब्दः उकारान्तः पुंलिङ्गशब्दः षष्ठीविभक्तेः एकवचनं। बहुशब्दः उकारान्तः नपुंसकलिङ्गशब्दः द्वितीयाविभक्तेः एकवचनं। हातुम् इति किं? भवन्तः अपि तदेव चिन्तितवन्तः खलु? तदेव समीचीनं। हा धातोः तुमुन्नन्तम् अव्ययम्। बहु सुन्दरम्। एवमेव प्रगतिं कुर्मः वयं सर्वेपि। इच्छत् इति शब्दः कीदृशः? तकारान्तः पुंलिङ्गः, किन्तु इच्छन् इति रूपं प्रथमाविभक्तेः एकवचने। विचारमूढशब्दः कीदृशः? अकारान्तः पुंलिङ्गः प्रथमाविभक्तेः एकवचनं दर्शयति। अनन्तरम् अस्माकं प्रतिभासि इति क्रियापदं, तत् कथमस्ति? प्रति इति उपसर्गपूर्वकः भा धातुः परस्मैपदी धातुः, तस्य वर्तमानकालस्य मध्यमपुरुषस्य एकवचनं प्रतिभासि इति। अनन्तरम् अस्मत् शब्दः दकारान्तः त्रिलिङ्गकः, तस्य षष्ठीविभक्तेः एकवचनं। ततः अग्रे युष्मत् शब्दः एषोऽपि दकारान्तः त्रिलिङ्गकः, तस्य प्रथमाविभक्तेः एकवचनम्। एवं क्रमेण सर्वेषां पदानां व्याकरणदृष्ट्या परिचयः अपि अस्माकं जातः। बहुविधशब्दाः अस्माकं परिचिताः इति भासते। गच्छता कालेन यदा वयं बहून् श्लोकान् एवमेवं पठामः, सर्वोऽपि शब्दराशिः परिचितः एव। एतानि पदानि मम मित्राणि एव इति कदाचित् भासेत। तदर्थं पठनीयम् इति महत्त्वपूर्णं भवति। समासः कोऽपि अस्ति वा? अस्ति। एकम् आतपत्रं यस्मिन् तत् एकातपत्रम् इति बहुव्रीहि समासः। विचारे मूढः विचारमूढः, तत्र सप्तमी तत्पुरुषसमासः। एवं क्रमेण एषः द्वितीयः अपि श्लोकः अस्माभिः समापितः। तृतीयश्लोके तत्र सिंहस्य यः तर्कः अस्ति, इतोपि भिन्नप्रकारेण सः महाराजं बोधयितुम् इच्छति। तं श्लोकम् इदानीं पठामः श्लोकम्। भूतालुकम्पातव चेदियं गौरीका भवेत् स्वस्तिमती त्वदन्ते जीवन् पुनः शश्वदुपप्लवेभ्यः
प्रजाः प्रजानाथ पितेव पासि इति। इदानीं श्लोकपठनसमये किम् अभवत्? अत्र भूतानुकम्पा तव चेदियं गौः, अत्र स्थातव्यं भवति। यतिः आगतः, यतिः इत्युक्ते मध्ये यः विरामः स्वीक्रियते सः। तर्हि एका भवेत् स्वस्तिमती त्वदन्ते इति। यद्यपि एषः एक एव शब्दः इति भासते, किन्तु यदा वयम् एकेन छन्दसा कञ्चित् श्लोकं गायामः निश्चयेन मध्ये स्थातुं किमपि स्थानं भवति। अतः तद् स्थानं कल्पयित्वा तत्र अपेक्षानुसारं सन्धिविच्छेदं कृत्वा पठामः चेत् अर्थः अपि स्पष्टः भवति, छन्दोभङ्गः अपि न भवति। तं विषयं वयमत्र स्मर्तुं शक्नुमः। गौः एका, शश्वद् उपप्लवेभ्यः, अनन्तरं पिता इव, पितेव इति सन्धित्रयस्य अत्र विच्छेदं वयं कर्तुं शक्नुमः एतस्मिन् श्लोके। पदविभागः कीदृशः? भूतानुकम्पा तव चेत् इयं गौः एका भवेत् स्वस्तिमती त्वदन्ते जीवन् पुनः शश्वत् उपप्लवेभ्यः प्रजाः प्रजानाथ पिता इव पासि इति। अन्वयः कथं भवति? तव भूतानुकम्पा अस्ति चेत् त्वदन्ते इयम् एका गौः स्वस्तिमती भवेत्, प्रजानाथ जीवन् पुनः पिता इव प्रजाः शश्वत् उपप्लवेभ्यः पासि इति तस्य अन्वयः। कः अर्थः? एषः महाराजः सर्वेषामपि भूतानां विषये, प्राणिमात्रस्य विषये अत्यन्तम् अनुकम्पावान् इति अस्ति। सर्वेषामपि रक्षकः इति। सिंहः वदति, यदि भवान् तादृशः अस्ति तर्हि जीवरक्षणबुद्ध्या भवान् किं करिष्यति? केवलम् एकस्याः धेनोः एव रक्षणं करिष्यति खलु? भवतः प्राणत्यागानन्तरं किं रक्षितम् इति चेत् केवलम् एका धेनुः एव रक्षिता। किन्तु चिन्तयतु, यदि भवान् एतां त्यजति तर्हि जीवितः भूत्वा भवान् सम्पूर्णप्रजारक्षणं कर्तुं शक्नोति। यानि यानि सङ्कटानि राज्यस्य विषये भवेयुः तेभ्यः सङ्कटेभ्यः सर्वेषामपि रक्षणं कर्तुं शक्नोति खलु? अतः एतां त्यजतु इति सिंहः पुनः एकदा बोधयितुं प्रयत्नं करोति। एकदा पठामः। हे राजन्, यदि त्वं भूतदयां प्रदर्श्य धेनुं रक्षितुं प्रयत्नं करोषि तर्हि सः प्रयत्नोऽपि युक्तिहीनः। यदि त्वम् आत्मनः जीवं दत्त्वा धेनुं रक्षसि तर्हि तव मरणानन्तरम् इयम् एका गौः क्षेमेण जीवति। यदि त्वं जीवसि तर्हि अनेकाः प्रजाः रक्षसि। स्वकीयप्राणैः एकस्याः धेनोः रक्षणम् उचितम् उत जीवता त्वया कोटिशः जनानां रक्षणम् उचितम्? अत्र युक्तं किम् इति त्वमेव चिन्तय इति तस्य उपरि एव पातयति। भवानेव चिन्तयतु इति वदति। अन्वयरचनां पश्यामः। अत्रापि अस्ति इति अस्माभिः अध्याहारः कृतः। अस्ति चेत् इति क्रियापदं। का अस्ति चेत्? भूतानुकम्पा अस्ति चेत्। कस्य भूतानुकम्पा? तव महाराजस्य इति एकस्य क्रियापदस्य प्रपञ्चः। अपरं भवेत् इति अपरं क्रियापदं। का भवेत्? गौः भवेत्। कीदृशी? इयं गौः। पुनः कीदृशी? एका। कीदृशी भवेत्? स्वस्तिमती भवेत्। कदा भवेत्? त्वदन्ते, यदा तव अन्तः भवति तदनन्तरम् इति अर्थः। अग्रे प्रजानाथ इति सम्बोधनं।
क्रियापदस्य कृते बहून् प्रश्नान् पृच्छामः, किन्तु सम्बोधनं ततोपि पूर्वं स्थापनीयं भवति इति वयं शिक्षायां पठितवन्तः। अतः हे प्रजानाथ इति आरम्भः भवति पासि, रक्षसि इति अर्थः। कः रक्षसि? तत्र तु श्लोके कोऽपि शब्दः नास्ति, किन्तु रक्षसि इति मध्यमपुरुषस्य रूपम् इति कारणेन त्वम् इति स्पष्टम्। कीदृशः त्वं? जीवन् त्वं। काः पासि? प्रजाः पासि। कः इव पासि? पिता इव पासि। कदा पासि? शश्वत् पासि, निरन्तरं पासि। केभ्यः पासि? उपप्लवेभ्यः, संकटेभ्यः इति अर्थः। एवं क्रमेण अन्वयरचनापि अस्माभिः पठिता। पदविवरणं पठामः। भूतानुकम्पा इति आकारान्तः स्त्रीलिङ्गशब्दः, तस्य प्रथमाविभक्तेः एकवचनं। युष्मच्छब्दः दकारान्तः त्रिलिङ्गकः, षष्ठीविभक्तेः एकवचनं। चेत् इति अव्ययम्। इदम् इति शब्दः मकारान्तः स्त्रीलिङ्गकः, प्रथमाविभक्तेः एकवचनम् इत्यस्मिन् श्लोके दर्शयति इयम् इति। गोशब्दः कीदृशः? ओकारान्तः स्त्रीलिङ्गः, प्रथमाविभक्तेः एकवचनं। किन्तु रूपं कथं दृश्यते? गौः इति रूपं दृश्यते। एतादृशान् विषयान् वयं पृथक् लिखन्तः स्मः खलु। केवलं पुस्तके अस्ति चेत् पर्याप्तं न भवति। अस्माकं समीपे पृथक् लिखामः चेत् मस्तके तस्य अधिकरीत्या स्थितिः भवति। अतः वयं लिखन्तः एव स्मः इति वसिमि। एका कीदृशः शब्दः? आकारान्तः स्त्रीलिङ्गशब्दः, प्रथमाविभक्तेः एकवचनं। धातुः आगतः अस्ति, भूधातुः, परस्मैपदिधातुः। तस्य लिङ्लकारस्य, विधिलिङ्लकारस्य प्रथमपुरुषस्य एकवचनम् अत्र प्रयुक्तम् अस्ति, भवेत् इति। स्वस्तिमती इति कीदृशः शब्दः? ईकारान्तः स्त्रीलिङ्गशब्दः, तस्य प्रथमविभक्तेः एकवचनं। त्वदन्तशब्दः अकारान्तः नपुंसकलिङ्गः, अत्र सप्तमीविभक्तेः एकवचनं दृश्यते। जीवच्छब्दः तकारान्तः पुंलिङ्गः, प्रथमविभक्तेः एकवचने एतस्मिन् श्लोके अस्ति। पुनः इति वा शश्वत् इति वा द्वयमपि अव्ययम्। अग्रे उपप्लव इति शब्दः कीदृशः? अकारान्तः पुंलिङ्गः, तस्य पञ्चमीविभक्तेः बहुवचनम्, उपप्लवेभ्यः इति। अनन्तरम् आकारान्तः स्त्रीलिङ्गः प्रजाशब्दः। वयं पूर्वम् एतं स्मरामः खलु। कीदृशः? नित्यबहुवचनान्तः शब्दः। अत्र तु प्रथमाविभक्तेः प्रयोगः कृतः अस्ति। नित्यबहुवचनान्तं शब्दं वयं पूर्वतनमपि स्मर्तुं शक्नुमः इत्यस्मिन् सन्दर्भे। प्रजानाथ इति शब्दः कीदृशः? पुंलिङ्गः, अकारान्तः, तस्य सम्बोधने प्रथमाविभक्ति एकवचनम्। इतः पूर्वतनश्लोके कोविदमध्ये सम्बोधनपदं न आगतम्, अतः एषोऽपि अस्माकं कृते नूतनः विषयः। ऋकारान्तः पितृशब्दः, पुंलिङ्गः, प्रथमाविभक्तेः एकवचनं दर्शयति, पिता इति। इव इति अव्ययम्। अनन्तरं पा धातुः परस्मैपदी, तस्य वर्तमानकालस्य लट् लकारस्य मध्यमपुरुषस्य एकवचनं पासि इति। इदानीं पिता इति रूपमस्ति, आकारान्तः इति शब्दः श्रूयते, किन्तु ऋकारान्तमस्ति। वयं पूर्वं त्रिषु अपि अभ्यासक्रमेषु यद्यत् पठितवन्तः तस्य सर्वस्य स्मरणं करणीयं। वयं तु प्रथमसमये एव चिन्तितवन्तः परीक्षार्थं पठनम् अस्माकं कार्यं न। वयं सर्वे संस्कृतार्थं पठामः, संस्कृतम् अवगन्तुं पठामः। यदि पूर्वतनं सर्वं स्मरामः तर्हि इदानीं पठ्यमानानां विषयाणाम् इतोपि अधिकलाभं प्राप्तुं शक्नुमः। अन्यथा अग्रे अग्रे गच्छन्तः
पूर्वतनं विस्मरामः चेत् लाभः न भवति। अस्माकमपि सः एव अनुभवः। अतः पूर्वतरं सर्वमपि एतेन व्याजेन स्मरन्तः गच्छामः। अस्तु, समासान् पश्यामः तर्हि। भूतेषु अनुकम्पा, भूतानुकम्पा इति सप्तमी तत्पुरुषः। तव अन्तं, तवान्तं, तस्मिन् इति त्वदन्ते इति षष्ठी तत्पुरुषसमासः। एवं क्रमेण वयं सप्तमपाठस्यापि अन्वयक्रमरचनाम् अत्र समापितवन्तः। अग्रे अष्टमपाठे पुनर्मिलामः।